देवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः बलविक्रलाय नमः बलविक्रलाय नमः बालाय नमः बलप्रथमदाय नमः सर्वभूततमनाय नमः मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मणो शिवो मे अस्तु सदा मां शिवो नामस्वदिति सेविता नमोऽभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मणो शिवो मे अस्तु सदा मां शिवो नाम